नमो नमः। अस्याम् ईपीजी पाठशालायां भवतां समेषां हार्दं स्वागतम्। अहं बिहारीलाल शर्मा, नवदेहलीस्थ श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य ज्योतिष विभागे आचार्य। अद्य ज्योतिषशास्त्रस्योद्भवो विकासश्च इत्यस्मिन् विषये वेदांगत्वेन ज्योतिषशास्त्रस्य विकासः इति विषयमधिकृत्य वयं पठिष्यामः। अस्य पाठ्यांशस्य कानिचित् तत्त्वानि वर्तन्ते। तानि ज्योतिषशास्त्रस्य वेदांगरूपेण विकासः, वेदांगज्योतिषग्रन्थस्य परिचयः, अन्यवेदांगेषु ज्योतिषस्य स्वरूपं, महाभारते ज्योतिषविषयक विवेचनं च। एतानि चत्वारि पाठ्यांशतत्त्वानि वर्तन्ते। वस्तुतः ज्योतिषशास्त्रस्य ज्ञानं विना मानवः किमपि कर्तुं न प्रभवति। मानवस्य सर्वाण्यपि कार्याणि ज्योतिषशास्त्रेणैव सम्भवन्ति। व्यवहारार्थं प्रतिदिनम् उपयुज्यमानाः तिथि सप्ताह पक्ष मास ऋतु अयन वर्षादयः अनेनैव शास्त्रेण अवज्ञातुं शक्यन्ते। मानवो यदि एतद् विषयकं ज्ञानं कर्तुं न प्रभवति तदा पर्वणाम्, उत्सवानां, प्राचीनेतिहासस्य च ज्ञानं कर्तुं न शक्नोति। अशिक्षिताः भारतीयकृषकाः अपि व्यवहारोपयोगी ज्योतिषज्ञानेन परिचिताः भवन्ति। तैरपि ज्ञायते यत् कस्मिन् नक्षत्रे वर्षा सुतरां भवति, कदाच बीजवपनं करणीयं। चन्द्रमा यदा जलचर राशौ स्थितो भवति, जलचर नक्षत्रेषु वा भवति, तदा वर्षा संजायते। वाराही संहितायाम् एतादृशाः सिद्धान्ताः विवर्णिताः सन्ति। यान् अवलम्ब्य जलचर नक्षत्रेषु वर्षा योजनं भवितुं शक्नोति। भूगर्भात् प्राप्तानां वस्तूनां कालनिर्धारणं ज्योतिषशास्त्रेण सम्यक्तया क्रियते। सृष्टिरहस्य ज्ञानमपि ज्योतिषशास्त्रेण विशिष्टतया क्रियते। प्राचीनकालादेव भारतवर्षे सृष्टिरहस्यज्ञानार्थं ज्योतिषशास्त्रस्य उपयोगः क्रियमाणो अस्ति। सिद्धान्तज्योतिषस्य ग्रन्थेषु सृष्टेः विवेचनम् अवश्यमेव क्रियते। प्रकृतौ स्थितानाम् अणूनां रहस्यं ज्योतिषे विशिष्टरूपेण उक्तमस्ति। ज्योतिषस्य आयुर्वेदे महती उपयोगिता दृश्यते। ज्योतिषज्ञानं विना औषधीनां निर्माणं यथाकालं नैव कर्तुं शक्यते। शास्त्रस्यास्य ज्ञानेन रोगाणां जननकालः, प्रभावकालः, उपशमनकालश्च अवज्ञातुं शक्यन्ते। शास्त्रस्यास्य विशिष्टा उपयोगिता अस्ति यत् शास्त्रमिदं मानवजीवनस्य प्रत्यक्षपरोक्षरहस्यानां सूत्रां विश्लेषणं करोति। कस्यचन शास्त्रस्य सम्यक् ज्ञानप्राप्त्यै तदितिहासविश्लेषणम् अवश्यमेव करणीयं भवति। वैदिककाले संहितासु, ब्राह्मणेषु, आरण्यकेषु, उपनिषत्सु च यत्र तत्र ज्योतिषविषयकी चर्चा समुपलभ्यते। वेदांगकाले ज्योतिषविषयकाः स्वतन्त्रग्रन्थाः विरचिताः अभवन्। यतो हि कालेऽस्मिन् शिक्षा, कल्प, निरुक्त, व्याकरण, ज्योतिष, छन्द इति वेदस्य षडङ्गानि प्रादुरभवन्। वेदोपकारकत्वात् रामायण, महाभारत, स्मृतिपुराणादीनामपि वेदांगत्वं सिद्धं भवति। वेदांगानां ज्ञानं विना वेदार्थः सम्यग् रूपेण नैव ज्ञातुं शक्यः। तत्र का नाम शिक्षा? शिक्षतेति शिक्षा इति व्युत्पत्त्यनुसारम् अत्र ज्ञातुं शक्यते यद्यत्र वर्णस्वरादीनाम् उच्चारणविधेः विवेचनं भवति, शिक्षायां वर्णस्वरमात्रादीनाम् उपदेशनं भवति। शिक्षाविषयकग्रन्थाः प्रायशः 30 संख्याकाः समुपलभ्यन्ते। तेषु पाणिनीयशिक्षा, याज्ञवल्क्यशिक्षा चेति मुख्यतया गृह्यते। कल्पः श्रौतगृह्यधर्मसूत्राणां पारिभाषिक विवेचनं यत्र क्रियते तदेव कल्प उच्यते। कात्यायनादिभिः ऋषिभिः प्रतिपादितेषु श्रौतसूत्रेषु वेदोक्त यज्ञादीनां विवरणं प्राप्यते। पारस्करादिभिः ऋषिभिः
प्रणीतेषु गृह्यसूत्रेषु गृहस्थजीवनोपयोगिनां कर्मणां विवेचनं प्राप्यते। गौतमादिभिः ऋषिभिः प्रणीतेषु धर्मसूत्रेषु जीवनोपयोगिनां विषयाणां निर्देशनं प्राप्यते। शूल्वसूत्रेषु यज्ञवेदिका निर्माणविषयकं विवेचनं प्राप्यते। निरुक्तं निरुच्यते इति निरुक्तम् इति व्युत्पत्त्या यस्मिन् शास्त्रे पदविभागपुरस्सरं मन्त्रार्थदेवताः निरूप्यन्ते तन्निरुक्तमुच्यते। व्याकरणं व्याक्रियन्ते व्युत्पाद्यन्ते वा शब्दः अनेनिति व्याकरणं। यस्मिन् शास्त्रे प्रकृतिप्रत्ययविभागपुरस्सरं शब्दानामनुशासनं क्रियते तद्व्याकरणम् उच्यते। पाणिन्यादिभिः आचार्यैः प्रणीतमिदं शास्त्रं वेदपुरुषस्य मुखमुच्यते। ज्योतिषं ज्योतिषां सूर्यादिग्रहाणां बोधो यस्मिन् शास्त्रे भवति तज्ज्योतिषम् उच्यते। शास्त्रेऽस्मिन् ग्रहनक्षत्रधूमकेत्वादीनां ज्योतिःपदार्थानां स्वरूपाध्ययनं क्रियते। ग्रहनक्षत्राणां गतिस्थित्यनुसारं शुभाशुभफलकथनं क्रियते। ज्योतिश्चक्रविषयप्रतिपादकं ज्योतिषशास्त्रमिदं लब्धाचार्य आर्यभट्टादिभिः आचार्यैः प्रणीतमस्ति। छन्दःशास्त्रं शास्त्रेऽस्मिन् रचनायां वर्णमात्रायति प्रभृतीनां नियमनं क्रियते। पिङ्गलादिभिः आचार्यैः छन्दःशास्त्रं प्रवर्तितम्। वेदाङ्गज्योतिषं सर्वप्रथमम् अत्र वेदाङ्गरूपेण ज्योतिषशास्त्रस्य विवरणम् उपस्थाप्यते। वैदिककाले संहितादिषु यत्र तत्र ज्योतिषविषयिकी चर्चा समुपलभ्यते। तत्कालानन्तरं ज्योतिषम् अधिकृत्य स्वतन्त्रग्रन्थानां रचना प्रारब्धा। शिक्षादीनां वेदाङ्गानां भेदनिर्धारणानन्तरं वैदिकज्ञानप्राप्त्यै नवीना पद्धतिः जागृता बभूव। वैदिककाले संहितादयो वेदभागाः ज्ञानसामान्यत्वेन गृह्यन्ते स्म, यतो हि एतेषां प्रतिपाद्यविषयस्य लक्ष्यमेकमेवासीत्। तदागामिनी काले ज्ञानभण्डारस्याभिव्यक्त्यै वेदसम्बद्धानां तत्तदङ्गानाम् आवश्यकता सञ्जाता। अस्मादेव हेतुत्वात् ज्योतिषं पृथक् शास्त्ररूपेण प्रसिद्धिम् अलभत्। यज्ञानां सम्पादने तिथ्यादि मुहूर्तानाम् आवश्यकता सञ्जाता। अतएव शास्त्रमिदम् अल्पकाले एव व्यापकरूपेण प्रसिद्धं जातम्। 200 ईशव्याः साहित्यस्यावलोकनेनेदं ज्ञायते यत् ज्योतिषशास्त्रं ग्रहनक्षत्रज्ञानपर्यन्तमेव सीमितं नासीत्, अपितु धार्मिक राजनीतिक सामाजिक विषयेष्वपि शास्त्रस्यास्य उपयोगो भवति स्म। वेदांग ज्योतिषस्य रचना काल विषये मतैक्यं नास्ति। प्रोफेसर मैक्स मूलरः अस्य रचनाकालः ईशातः पूर्वं 300 इति मन्यते। प्रोफेसर वेबर ईस्वी पूर्वं 500 इति मन्यते। कोलब्रुक महोदयश्च ईस्वी पूर्वं 10+1400 इति मन्यते। वेदांग ज्योतिषे ऋग्वेद ज्योतिषं, यजुर्वेद ज्योतिषं, अथर्व ज्योतिषं च गृह्यन्ते। ऋग्वेद ज्योतिषम् आचार्य लब्धेन प्रणीतमस्ति। ग्रन्थेऽस्मिन् 36 कारिकाः सन्ति। यजुर्वेद ज्योतिषे 49 कारिकाः वर्तन्ते, यासु 36 कारिकाः ऋग्वेद ज्योतिषस्यैव वर्तन्ते। 13 कारिकाः नवीनाः संयोजिताः सन्ति। अथर्व ज्योतिषे 62 श्लोकाः वर्तन्ते। त्रिषु ग्रन्थेषु एतेषु फलितदृष्ट्या अथर्व ज्योतिषं महत्वपूर्णमस्ति। आलोचनात्मक दृष्ट्या वेदांग ज्योतिषे प्रतिपादितानां सिद्धान्तानां विश्लेषणेन ज्ञायते यत् ज्योतिषस्य नैके विषयाः अविकसिताः एव वर्तन्ते। वेदांग ज्योतिषस्य अयन नक्षत्र गणना लग्न साधनादि विषयाणां विश्लेषणं कुर्वन् डॉक्टर जे वर्गेश महोदयः नोट्स ऑन हिंदू एस्ट्रोनॉमी इति ग्रंथे लिखति। तत्काले प्रचलितस्य वेदांग ज्योतिषस्य नैके विषयाः स्थूलत्वं वहन्ति। वेदांग ज्योतिषस्य रचना विशिष्टरूपेण यज्ञयागादीनां कालविधानार्थं कृता आसीत्, न तु ज्योतिषतत्त्वानां प्रतिपादनार्थमिति। वेदांग ज्योतिषस्य समकालिकाः जैन ज्योतिष ग्रन्थाः सूर्यप्रज्ञप्तिः, चन्द्रप्रज्ञप्तिः, जम्बूद्वीपप्रज्ञप्तिः, ज्योतिष्करण्डकश्चेत्यादयः
एतद्विषयकाः स्वतन्त्रग्रन्थाः सन्ति। 100 ईस्वीतः 300 ईस्वीपर्यन्तकाले शास्त्रस्यास्य विशिष्टा उन्नतिः सञ्जाता। कृत्तिकादिनक्षत्रगणनायां राशिक्रमो निर्धारणं कर्तुं शक्यन्ते स्म, अतः अश्विन्यादिनक्षत्रगणना प्रारब्धा। सम्पाततारारूपेण रेवत्याः ग्रहणं जातमासीत्। कालेऽस्मिन् ज्योतिषस्य 18 प्रवर्तकाः आचार्याः सञ्जाताः, यै स्वदिव्यज्ञानेन ज्योतिषविषयकाः सिद्धान्तग्रन्थाः अन्य च ग्रन्थाः विरचिताः। सूर्यपितामहो व्यासो वसिष्ठोऽत्रि पराशरः कश्यपो नारदो गर्गो मरीचिमनुरङ्गिरः लोमशः पौलिशश्चैव च्यवनो यवनो भृगुः शौनको अष्टादशाश्चैते ज्योतिः शास्त्रप्रवर्तकः। पाराशर मतानुसारेण विश्वसिंहनारदो व्यासो वसिष्ठोऽत्रि पराशरः लोमशो यवनः सूर्यः च्यवनः कश्यपो भृगुः पुलस्त्यो मनुराचार्यः पौलिशः शौनको अंगिराः गर्गो मरीचिरित्येते ज्ञेया ज्योतिः प्रवर्तकाः। काश्यपस्याभिमतौ ज्योतिषशास्त्रस्य प्रवर्तकाः 18 संख्याकाः आचार्याः सन्तु, किन्तु पराशर ऋषेः अभिमतौ 19 संख्याकाः आचार्याः परिगणिताः सन्ति। ऋग्वेद ज्योतिषं कालस्यास्य आद्या विशिष्टा च रचना वेदांग ज्योतिषं मन्यते। वेदांग ज्योतिषस्य रचनाकाल विषये वैमत्यं परिदृश्यते, तथापि भाषा शैली विषयादि परीक्षणेन ज्ञायते यदस्य रचनाकालः 500 ईस्वी पूर्वम् इति मन्यते। ऋग्ज्योतिषस्य आदौ प्रतिपाद्य विषयस्य अभिवर्णनं क्रियते यथा 5 संवत्सरमयं युगाध्यक्षं प्रजापतिं दिनरत्वयन्मासाङ्गं प्रणम्य शिरसा शुचिः प्रणम्य शिरसा कालम् अभिवाद्य सरस्वतीं कालज्ञानं प्रवक्ष्यामि लब्धस्य महात्मनः। यस्य दिन ऋतु मास अयनानि अंगानि सन्ति तादृशं 5 संवत्सरात्मकं युगाध्यक्षं प्रजापतिं शिरसा नमस्कृत्य कालं प्रणम्य सरस्वतीं च अभिवाद्य महात्मनो लब्धस्य उक्त्यनुसारं कालज्ञानस्य वर्णनं करिष्यामीति ऋग्ज्योतिषे वर्णितमस्ति। यन्माघ शुक्ल प्रतिपदायां युगारम्भः पौष कृष्ण अमावास्यायां च युग समाप्ति जायेते यथा स्वराक्रमेते सोमार्कौ यदा साकं सवासवौ स्यात् तदादियुगं माघस्तपःशुक्लोऽयनं ह्युदक्। यदा धनिष्ठा नक्षत्रे सूर्यचन्द्रमसोः योगो भवति तदा युगारम्भो भवति। योगोऽयं माघ शुक्ल प्रतिपत्तिथौ जायते। अयनस्य चर्चा वैदिक कालात् भिन्ना प्राप्यते। युगेऽस्मिन् आश्लेषादिषु नक्षत्रेषु दक्षिणायनं धनिष्ठादिषु नक्षत्रेषु उत्तरायणं च आभिमन्यते। दिनमानस्य वर्णनं कुर्वता आचार्येण तद्वृद्धिहानि विषयकं प्रमाणमपि प्रदत्तमस्ति। घर्मवृद्धिरूपां प्रस्थः क्षपाह्रास उदगतौ दक्षिणे तौ विपर्यासः षण्मुहूर्त्ययनेन तु। उत्तरायणे उदकस्य एकप्रस्थस्यां दिनम् अभिवर्धते तावदेव रात्रेः क्षयो भवति। उत्तरायणे एषा स्थितिः विपरीता भवति। घर्मो दिनम् उच्यते, एकः प्रस्थ इति नाडिकः उच्यन्ते। 5 वर्षात्मकस्यैक युगस्य दिनादिमानम् इत्थं विवर्णितमस्ति। युगे सौरदिनानि 1800, युगे चान्द्रमासः 62, युगे सावन दिनानि 300 युगे चांद्र दिनानि 60 युगे क्षय दिनानि 30, युगे भगणः नक्षत्रोदयो वा 35
युगे चांद्र सावन दिनानि अष्टषष्ट्युत्तर सप्तदशशतं सौरवर्षे नक्षत्रोदयः सप्तषष्ट्युत्तर त्रिशतं प्रथमायनात् द्वितीयायन पर्यन्तं सौरदिनानि अशीत्यधिकशतं प्रथमायनात् द्वितीयायन पर्यन्तं सावन दिनानि त्रयशीत्यधिकशतं ऋग ज्योतिषस्य रचनाकाले ग्रहाणां राशीनां च स्पष्ट व्यवहारो नैव प्राप्यते। ऋग ज्योतिषे गणित विषयकं किमपि विशिष्टं विवेचनं नैव प्राप्यते। यज्ञादि विधाने काल ज्ञानार्थं नक्षत्र पर्व अयनादीनां विधानं प्राप्यते। याजुष ज्योतिषं यजुर्वेद ज्योतिषं ऋग ज्योतिषवत् एव विषयान् प्रस्तौति। विषय प्रतिपादने कश्चन मौलिक भेदो नैव दृश्यते। ग्रन्थेऽस्मिन् 49 संख्याकाः श्लोकाः सन्ति। तेषु च 30 श्लोकाः किञ्चित् पाठान्तरेण ऋग्वेद ज्योतिषादेव गृहीताः सन्ति। ते अपि श्लोकाः शब्दरचनादि दृष्ट्या भिन्ना इव प्रतिभान्ति। ऋग्वेद ज्योतिषस्य इव याजुष ज्योतिषस्य अपि प्रयोजनं पर्वज्ञानम् एवास्ति। यथोक्तं युगश्च पंचवर्षाणि कालज्ञानं प्रचक्षते। युगस्य निरूपणमपि प्राप्यते। यथा त्रिंशत्यह्नां षष्ठिरब्दः षट्चरतवोऽयने मासा द्वादश सूर्याः स्युरेतत् पंचगुणं युगम्। एकस्मिन् वर्षे षट्षष्ट्युत्तर त्रिशतं दिनानि षड् ऋतवः द्वे अयने द्वादश सौरमासाश्च भवन्ति। एतेषामेव पंचसंख्यया गुणेन युगं भवति। यथा षट्षष्ट्युत्तर त्रिशतं दिनानि पंचभिः गुणिते सति त्रिंशदुत्तराष्टादशशतं दिनानि। षड् ऋतवः त्रिंशद् ऋतवः द्वे अयने पंचभिः गुणिते सति 10 अयनानि। द्वादश सौरमासाः पंचभिः गुणिते सति षष्ठी सौरमासाः। षड् ऋतवः पंचभिः गुणिते सति 30 ऋतवः द्वे अयने 10 गुणिते सति पंचभिः गुणिते सति 10 अयनानि। द्वादश सौरमासाः पंचभिः गुणिते सति षष्ठी सौरमासाः। एकस्मिन् युगे 30 अष्टादशशतं दिनानि 30 ऋतवः 10 अयनानि षष्ठी सौरमासाश्च भवन्ति। एवमेव 30 अष्टादशशतं सूर्योदयाः द्विषष्टि चंद्रक्रमाश्च जायन्ते। तथैव 35 अष्टादशशतं नक्षत्रोदयाः 34 अयनानि। 24 पर्वाणि 67 पर्यायाश्च भवन्ति। यजुर्वेद ज्योतिषे अधिमास हेतुरित्थं विवर्णितोऽस्ति। द्यूनं द्विषष्ठिर्भागेन हेयं सूर्यात् सपार्वणं यत्कृतावुपजायेते मध्ये चान्ते चाधिमासकौ। वेदांग ज्योतिषीय पंचांगे चांद्रमासापेक्षया सौरवर्षमाने अधिका अशुद्धयः सन्ति। वस्तु तत्र स्थूल पद्धति गृहीता अस्ति। वेदांग ज्योतिषे केवलं सूर्यचंद्रग्रहयो गतयः व्याख्याताः सन्ति। अन्येषां ग्रहाणां विषये न किमपि विशिष्टं वर्णनं प्राप्यते। सूर्यचंद्रमसोः अपि मध्यममानम् एव निर्दिष्टं न तु स्पष्टमानमिति। वस्तुतो मध्यम स्थित्यपेक्षया स्पष्ट स्थितिः सूर्यस्य द्वाभ्याम् अंशाभ्यां चन्द्रस्य अष्टांशैश्च अग्रे पश्चाद् वा भवति। उभयोः अन्तरमेव फलसंस्कारः उच्यते। वेदांग ज्योतिषे स्पष्टगति विषये नैव किञ्चित् उक्तमस्ति। वेदांग काले ग्रहणस्य ज्ञानं तु आसीदेव। तत्र नक्षत्रमाश्रित्यैव सूर्यचन्द्रमसोः स्थितिः निरूपिता अस्ति। राशि ज्ञानाभावे अपि सौरमासस्य स्पष्टरूपेण उल्लेखः प्राप्यते। चान्द्र सौरमासयोः सम्बन्धोऽपि वर्णितोऽस्ति। ऋतूनाम् आरम्भतिथेः उल्लेखः प्राप्यते। कालविभागस्य वर्णनं विशिष्टतया प्राप्यते। अथर्वज्योतिषम् अथर्वज्योतिषे 6200 श्लोकाः 14 प्रकरणानि च सन्ति। अत्र पितामह कश्यपयोः संवादो अस्ति। अथर्वज्योतिषे फलित ज्योतिषस्य विवेचनं प्राप्यते। अत्र काल विभाजनं रौद्र सौम्य कर्म योग्य नक्षत्राद्युल्लेखः
करणादीनि च प्रतिपाद्य विषयत्वेन गृहीताः सन्ति। यथोक्तमस्ति तत्र तिथिरेकगुणा प्रोक्ता नक्षत्रं च चतुर्गुणं वारश्चाष्टगुणः प्रोक्ता करणं षोडशान्वितम् द्वात्रिंशद्योगस्तारा षष्टिसमन्विता चन्द्रः षट्गुणः प्रोक्तस्तस्मात् चन्द्रबलाबलम्। ग्रहाणां वर्णनं तत्र यथा आदित्यः सोमो भौमश्च तथा बुध बृहस्पतिः भार्गवः शनैश्चरश्चैव एते सप्तदिनाधिपाः। एतानि सप्त वासराणां नामानि सन्ति। श्लोकान्तरेषु वासर प्रसंगे ग्रहाणाम् अन्यानि नामानि वर्णितानि सन्ति, यथा सूर्यः, लोहितांगः, सोमसुतः, देवगुरुः, गुरुः, भृगुः, शुक्रः, सूर्यसुतश्चेति षट्श्लोकानन्तरं लिखितमस्ति। अल्पग्रन्थं महार्घं च प्रवक्ष्यामि भृगोमतम्। एतदनन्तरं 62 श्लोकाः सन्ति। अथर्वज्योतिषे जातकशास्त्रं बीजरूपेण प्राप्यते। भागोऽयं महत्त्वाधायको अस्ति। ग्रह उल्का विद्युदादिभिः नक्षत्राणां सम्पीडने सति प्रत्येकं नक्षत्रवर्गे जायमान भयस्य वर्णनं कृतमस्ति। ग्रहोल्का शनिनिर्घातैः कंपदाहैश्च पीड्यते यद्यद्भयं भवति तत् प्रवक्ष्याम्यशेषतः। अत्रोक्तेन ग्रहशब्देन सूर्यादिग्रहा एव गृहीताः सन्ति। अन्ते पितामह कश्यपयोः संवादवर्णनपुरस्सरम् उक्तमस्ति। आत्मज्योतिषमित्युक्तं स्वयमुक्तं स्वयंभुवा तत्त्वतः पृच्छमानस्य काश्यपस्य महात्मनः। य इदं पठते विप्रो विधिवच्च समाहितः यथोक्तं लभते सर्वम् आम्नाय विधिदर्शनात्। ग्रन्थे एतन्न कुत्रचिदपि लिखितमस्ति यदयं ग्रन्थः अथर्वज्योतिषम् अस्ति, किन्तु अन्तिमे श्लोके आम्नाय विधिदर्शनात् इति शब्देन कथनस्य अस्य पुष्टिः भवति। यद्यपि अयं ग्रन्थः ऋग्वेद यजुर्वेद ज्योतिष ग्रन्थापेक्षया नवीनो अस्ति, तथापि अस्य प्राचीनता तथैव वर्तते। अत्रापि मेषादि राशीनाम् उल्लेखो नैव दृश्यते। एवमेव वेदांगेषु अन्येषु कल्प व्याकरण निरुक्तादिष्वपि प्रसंगवशाद् ज्योतिष विषयकं विवेचनं प्राप्यते। तत्र कल्पसूत्रे ज्योतिष विषयक चर्चा एवं कृता अस्ति। कल्पसूत्रेषु मासानां नक्षत्र प्रयुक्तानि नामानि विवर्णितानि सन्ति, यथा श्रावण्यां पौर्णमास्यां श्रवणकर्म आश्वलायन गृह्यसूत्रे। कुत्रचिच्च ऋतूनाम् उल्लेखो दृश्यते। तत्र वसंत ऋतोः आरम्भः कृतो अस्ति। तिथिशब्दो नैव कुत्रचित् प्रयुक्तो अस्ति, किन्तु प्रयुक्तेषु नैकेषु वाक्येषु चतुर्दशीत्यादिका शब्दाः तिथिवाचकत्वेन प्रयुक्ताः सन्ति। मार्गशीर्ष्यां प्रत्यवरोहणं चतुर्दश्यां गृह्यसूत्रे। हेमन्तशिशिरयोश्चतुर्णां परपक्षाणाम् अष्टमी स्वष्टकाः गृह्यसूत्रे। अध्यायोपाकरणं श्रावणस्य पञ्चम्यां नैकेषु स्थलेषु अयनस्य विषुवस्य चोल्लेखो दृश्यते। ध्रुव अरुन्धति सप्तर्षीणामपि वर्णनं प्राप्यते। ध्रुवम् अरुन्धति सप्तर्षीणीति दृष्ट्वा वाचं विसृजेत्। पारस्कर गृह्यसूत्रेष्वपि ज्योतिष विषयकं विवेचनं यत्र तत्र प्राप्यते, यथा मार्गशीर्ष्यां पौर्णमास्याम् आग्रहायणीकम्। पारस्कर गृह्यसूत्रम् आश्वलायन सूत्राद् नवीनं प्रतीयते, यतो हि यत्र आश्वलायन सूत्रोक्ताः बहवो विषयाः विवर्णिताः सन्ति। विवाह नक्षत्र विषये तत्र उक्तमस्ति। त्रिषु त्रिषु उत्तरादिषु स्वातौ मृगशीर्षे रोहिण्यां पारस्कर गृह्यसूत्रे। कृषिकर्म विषये अपि नक्षत्र विवेचनं प्राप्यते। तत्र
ज्येष्ठायां क्षेत्रकर्षणम्। मूलनक्षत्रे जातस्य मनुष्यस्य फलमुक्तमस्ति यथा मूलांशे प्रथमे पितुर्नेष्टो, द्वितीये मातुस्तृतीये धनधान्यस्य, चतुर्थे कुलशोकावहः स्वयं पुण्यभागी स्यात्। पारस्कर गृह्य सूत्रे उपर्युक्ते वाक्ये मूल नक्षत्रस्य चत्वारः अंशाः विविक्ताः सन्ति। एवमेव हिरण्यकेशियादिषु सूत्रेष्वपि ज्योतिषविषयाः विविक्ताः सन्ति। बौधायन सूत्रे मीनमेषादि राशीनाम् उल्लेखः प्राप्यते। इत्थं तत्तत् सूत्रेष्वपि प्रसंगवशात् न्यूनातिरिक्तं निरुक्ते अपि ज्योतिषविषयकं विवेचनं प्राप्यते। यथा सप्तऋषीणानि ज्योतिंसि इति वाक्ये सप्तर्षीणां विवेचनं प्राप्यते। अधोलिख्यमानेषु वाक्येषु दिनरात्रि शुक्लपक्ष कृष्णपक्ष उत्तरायण दक्षिणायनेति नामानि उल्लिखितानि सन्ति। अथ ये हिंसामाश्रित्य विद्यामुत्सृज्य महत् तपस्तेऽपि रेचिरेण वेदोक्तानि वा कर्माणि कुर्वन्ति ते धूमम् अभिसंभवन्ति। धूमाद्रात्रिं रात्रेरपक्षीयमाणम् पक्षम् अपक्षीयमाण अपक्षादक्षिणायनम् दक्षिणायनात् पितृलोकं प्रतिपद्यन्ते। अथ ये हिंसामुत्सृज्य विद्यामाश्रित्य महत्तपस्तेऽपि रे ज्ञानोक्तानि वा कर्माणि कुर्वन्ति ते अर्चिरभिसंभवन्त्यर्चिषाहेरह्न आपूर्यमाणपक्षम् आपूर्यमाणपक्षाद् उदगयनम् उदगयनाद्देवलोकम् देवलोकादादित्यम् आदित्याद्वैद्युतम् वैद्युतान्मानसम् मानसः पुरुषो भूत्वा ब्रह्मलोकम् अभिसंभवन्ति तेन पुनरावर्तन्ते। शिष्टादन्दशूका यत् ईनं न जानन्ति तस्मादिदं वेदितव्यम् अथाप्याह। एवमेव दिन रात्रि पक्षायनादीनाम् उल्लेखः प्राप्यते। यथा तत्रैव निरुक्ते चतुर्दशाध्याये कथितमस्ति युगसहस्रान्तम् अहर्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां ते अहोरात्रविदो जनाः इति। व्याकरणे ज्योतिष विवेचनम्। पाणिनीय व्याकरणे प्रसंगवशात् ज्योतिष विषयकः उल्लेखः प्राप्यते। कानिचन सूत्राणि अत्र विलिख्यन्ते यत्र ज्योतिष संबद्धं विवेचनं प्राप्यते। वेदेषु कुत्रचित् संवत्सरस्यार्थे प्रयुक्तौ वर्षहायन शब्दौ पाणिनी व्याकरणे प्राप्येते। तत्र सूत्रमस्ति वर्षालुक् च। चैत्रादि मासानां नक्षत्र प्रयुक्तानि नामान्यपि आगतानि सन्ति। यथा सूत्राणि वर्तन्ते सास्मिन् पौर्णमासीति लिङ्गचोर्ध्वमहोर्तिके पुष्यतिष्यौ नक्षत्रे विभाषा फाल्गुनी श्रवणा कार्तिकी चैत्रिभ्यः नक्षत्रेण युक्तः कालः कालेभ्यो भववत् गावा पृथ्वी छन्दसि पुनर्वस्वोरेकवचनं विशाखयोश्च फाल्गुनी प्रोष्ठपदानां च नक्षत्रे विभाषाग्रह इत्यादिषु सूत्रेषु ज्योतिष संबद्धाः शब्दाः प्रयुक्ताः सन्ति। स्मृतिषु ज्योतिष विवेचनम्। स्मृति ग्रंथेष्वपि ज्योतिष विषयक चर्चा बहुत्र लभ्यते। आचाराध्यायेषु प्रायश्चित् प्रसंगेषु विशिष्टतया वर्णनं प्राप्यते ज्योतिषस्य। स्मृतयो धर्मशास्त्र रूपेण अभिमन्यन्ते तासु युगमान तिथिवार नक्षत्र योग करण लग्न मुहूर्तादीनामाधिक्येन आवश्यकता भवति। यतो हि आचार विचारे काल ज्ञानस्य विशिष्टं महत्त्वमस्ति। यथोक्तं मनुस्मृतौ यच्चत्वारिह युगानि द्वादशसाहस्रैर्दैवयुगं देवयुगानां सहस्रेण ब्रह्मण एकाहस्तावत् एव रात्रयश्च मनुष्याणां मासेन दैवो अहोरात्रः पैत्रः वर्षेण तु दैवः दैवे युगसहस्रे द्वे ब्रह्मो अहोरात्रो मनुष्याणां तु कल्प इति। उपर्युक्तावबोधस्य कृते
तत्सम्बद्धाः स्मृतिश्लोकाः अत्र न प्रदीयन्ते विस्तरभयात्। याज्ञवल्क्य स्मृतौ नवग्रहाणाम् उल्लेखो दृश्यते। सूर्यसोमो महीपुत्रः, सोमपुत्रो बृहस्पतिः, शुक्रः शनैश्चरो राहुः, केतुश्चैते ग्रहाः स्मृताः। याज्ञवल्क्य स्मृतौ एवमेव क्रान्तिवृत्तस्य 12 भागा अपि समुक्ताः सन्ति। श्राद्धम् उद्दिश्यापि वर्णनं प्राप्यते, यथा अमावास्याष्टका वृद्धिः, कृष्णपक्षोऽयनद्वयं, द्रव्यं ब्राह्मणसम्पत्तिर्विश्वत् सूर्यसङ्क्रमः। याज्ञवल्क्य स्मृतौ प्रथमाध्याय। अत्र सूर्यसङ्क्रम इति शब्दः आगतो अस्ति। अनेन ज्ञायते यत् तदानीं मेषादिराशीनां प्रचारः आसीदेव। नक्षत्राणि अधिकृत्यापि वर्णनं प्राप्यते, यथा कृत्तिकादिभरण्यन्तम् इति याज्ञवल्क्य स्मृतौ। एवमेव तत्तत् स्थलेषु ज्योतिषसम्बद्धाः अनेके विषयाः प्रसङ्गोपयोगिनः उद्धृताः सन्ति। ग्रहनक्षत्राणां शुभाशुभफलानि अपि निर्दिष्टानि सन्ति। अशुभफलानां परिहारोपायाः अपि तत्र वर्णिताः सन्ति। याज्ञवल्क्य स्मृतौ अपि मेषादिराशीनां नामानि नैव विवर्णितानि सन्ति। इत्थम् अन्येष्वपि स्मृतिग्रन्थेषु प्रसंगोपयोगिनी ज्योतिष विषय चर्चा समुपलभ्यते। महाभारते ज्योतिष विषयकं विवेचनम्। महाभारते बहवो ज्योतिष संबद्धाः विषयाः विविक्ताः सन्ति। महाभारते आगतानां ज्योतिष विषयाणां साररूपम् अत्रोपस्थाप्यमानम् अस्ति। महाभारतस्य 3 स्वरूपाणि मन्यन्ते। प्रथमं जयो नाम इतिहासः अस्ति। द्वितीयं भारतं नाम आख्यानं वर्तते। तृतीयं च महाभारतं लक्षश्लोकात्मकम् इति। महाभारतकाले ग्रहगतिज्ञानं समृद्धम् आसीत्। ग्रहाणां गतिविषये विशिष्टं चिन्तनं प्राप्यते तत्र। अथ संवत्सराणां च मासानां च क्षयं तथा पक्षक्षयं तथा दृष्ट्वा दिवसानां च संक्षयम्। पंच संवत्सरात्मिकायाः युगपद्धतेः उल्लेखः केषुचित् स्थलेषु प्राप्यते। पंचानां पाण्डुपुत्राणां जन्म क्रमशः एकवर्षानन्तरं जातमासीत् विषयस्मिन् लिखितमस्ति। अनुसंवत्सरं जाता अपि ते कुरुसत्तमाः, पाण्डुपुत्रा व्यराजन्त पंचसंवत्सरा इव। आदिपर्वणि महाभारते निम्नलिखितैः श्लोकैः इदं सिद्धं भवति यत् तदानीं चैत्रवैशाखमासौ एव वसन्तऋतुरूपेण अभिमन्येते स्म। यथा कौमुदे मासी रेवत्यां, शरदन्ते हिमागमे, स्फीतशस्यसुखे काले उद्योगपर्वणि। तेषां पुण्यतमा रात्रिः पर्वसन्धौ स्म शारदी, तत्रैव वसतामासीत् कार्तिकी जनमेजय वनपर्वणि। इत्थं तत्तत् स्थलेषु ज्योतिष विषयक तत्त्वानां विवेचनं प्राप्यते। एतदतिरिच्य पुराणेष्वपि ज्योतिषीय प्रसंगो दृश्यते। गरुड़ पुराणे निष्कर्षरूपेण विषयाः प्रपञ्चिताः सन्ति। सामान्यतया सूर्यव्यूहवर्णनं, ज्योतिषशास्त्रकथनं, नक्षत्राणां कृत्तिकातो गणना, नक्षत्रदेवताकथनं, योगिनी स्थान स्थितिनिर्णयः, सिद्धियोगः, अमृतयोगः, दशाफलं, यात्राविचारः, चन्द्रशुद्धिकथनं चेत्यादि विषयाः सम्यक्तया विविक्ताः सन्ति तत्र। एतदतिरिच्य वेदांगकालस्य अन्येऽपि ज्योतिषशास्त्रनिरूपकाः ग्रन्थाः सन्ति, येषु शास्त्रस्यास्य निरूपणं यथा योगं कृतमस्ति। इत्थं वेदांगत्वेन शास्त्रस्यास्य विकासक्रमः मया उपस्थापितः। व्यवहारे अस्य शास्त्रस्य उपयोगित्वम् अपि प्रतिपादितम् अस्ति। तत्र याजुष्ज्योतिषे, ऋक्ज्योतिषे, अथर्वज्योतिषे शास्त्रस्यस्य वर्णनं कथं कृतमस्ति एतदपि मया अत्र उपस्थापितम्। महाभारते शास्त्रस्यास्य यत्किमपि वर्णनं प्राप्यते तदपि मया अत्र उपस्थापितम्।
अग्रिमे पाठ्यांशे वयं सिद्धान्तस्कन्धस्य विकासात्मकं स्वरूपम् इति विषयम् अधिकृत्य पठिष्यामः। तावत्पर्यन्तं नमस्कारः, धन्यवादः।